अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्ता यस्यैते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्। ह्यस्तनकक्ष्यायाम् अस्माभिः अधीतं यत् ब्रह्मात्मकस्य मोक्षस्य निर्वर्त्यादिकर्मता चतुष्टयी अपि नास्ति। मोक्षः न निर्वर्त्यः नापि विकार्यः नापि प्राप्यः न वा संस्कार्यः। कथं ब्रह्मात्मकस्य मोक्षस्य संस्कार्यत्वं नास्ति? कथं ब्रह्मणि गुणाधानं वा दोषापनयनं वा कर्तुं न शक्यते इति विस्तरेण चिन्तितं। तदनन्तरं मास्तु नाम कर्मता चतुष्टयी पंचमः प्रकारः कश्चित् स्यात् किल इति शंका कृता। पंचमी विधा काचित् भविष्यति इति शंका कृता। सा शंकापि अपाकृता। चतस्ॄणां विधानां मध्ये अन्यतमया क्रियाफलत्वं व्याप्तं वर्तते। अतः क्रियाफलत्वं भवेत् चेत् चतुर्षु अन्यतमत्वम् अपेक्षितमेव। चतुर्षु अन्यतमत्वं नास्ति चेत् क्रियाफलत्वम् अपि नास्ति इति अन्ततो गत्वा पठितम्। अनन्तरम् एका शंका आगता। भाष्यकारैः उक्तम् अस्ति तस्मात् ज्ञानम् एकं मुक्त्वा क्रियायाः गन्धमात्रस्याप्यनुप्रवेशः इह नोपपद्यते। किमवगम्यते अनया पंक्त्या इत्युक्ते ज्ञानम् इति एका क्रिया अनुमन्यते, अन्या कापि क्रिया न अनुमन्यते इति अवगम्यते। एतदनुसारेण शंका काचित् योजिता आसीत्। तत्किं पश्यन्तु, अस्माभिः यत् PDF प्रेषितं तत्र 128 पेज 28,100 पुटसंख्या वर्तते। तत्किं मोक्षे क्रियैव नास्ति, तथा च तदर्थानि शास्त्राणि तदर्थाश्च प्रवृत्तयः अनर्थकानि इत्यतः उपसंहारव्याजेन आह तस्मात् ज्ञानमेकं मुक्त्वा क्रियायाः गन्धमात्रस्याप्यनुप्रवेशः इह नोपपद्यते इति। एतावत्पर्यन्तं गते पाठे ह्यः अस्माभिः आलोचितम्। इतः परम् अग्रिमं विचारं पश्यामः। इतः परं भाष्ये शंका कृता वर्तते। ननु ज्ञानं नाम मानसिक क्रिया न वैलक्षण्यात् इति भाष्यं वर्तते। वयम् अस्याः भाष्यपङ्क्तेः अर्थं पश्यामः चेत् किं प्रतीयते इत्युक्ते ज्ञानं मानसिक क्रियैव खलु इति पूर्वपक्षः। न इति तस्य खण्डनं कृतं भगवत्पादैः। ज्ञानं मानसिक क्रिया न इति उक्तम् इति प्रतीयते। इदं तु विवरणानुसारी व्याख्यानं, किन्तु भामतीकारैः कः पन्थाः अनुस्रियते इत्युक्ते ज्ञानं मानसिक क्रिया इति अयमंशः अङ्गीक्रियते। अमुम् अंशम् अङ्गीकृत्य भामतीकाराः वदन्ति यद्यपि ज्ञानं नाम मानसिक क्रिया तथापि सा क्रिया विधेया नास्ति। विभागः कश्चित् प्रदर्श्यते, का क्रिया विधेया भवति, का क्रिया विधेया न भवति इति विभागं कृत्वा प्रदर्शयन्ति। सर्वापि क्रिया विधेया इति नियमो नास्ति इति इमम् अंशम् अद्य वयं पठामः। तत्र शंकापि तदनुसारेण एव योजनीया। इत्युक्ते ज्ञानस्य ज्ञानं मानसिक क्रिया इति अङ्गीकृत्य शंकापि योजनीया, समाधानं च वक्तव्यम् इति स्थितिः अस्ति। पश्यन्तु, अथ ज्ञानं क्रिया मानसी कस्मान्न विधिगोचरः। भोः, ज्ञानमित्युक्ते मानसिक क्रिया खलु, तर्हि सा क्रिया अपि विधेया भवितुम् अर्हति। कस्मात् न विधिगोचरः, कस्मात् विधिविषयत्वं मानसिक क्रिया या वर्तते तस्यां नास्ति इति आशयः। कस्माच्च तस्याः फलं निर्वर्त्यादिषु अन्यतमं न मोक्षः। तर्हि सा क्रिया विधेया, सा क्रिया अनुष्ठीयते चेत् अदृष्टद्वारा मोक्षः फलं भवितुम् अर्हति किल। तस्याः क्रियायाः फलं
निर्वर्त्यादिषु अन्यतमं भवितुम् अर्हति मोक्षाख्यम् इति चोदयति इति प्रश्नं करोति ननु ज्ञानमिति। भाष्यकारः परिहरति परिहरति न कुतः वैलक्षण्यात्। इदानीं वैलक्षण्यम् इत्युक्ते ज्ञानस्य मानसक्रियात्वमेव नास्ति इति न। ज्ञानं मानसिक्रिया इति अयम् अंशः तु अङ्गीक्रियते, विधेयत्वं तस्याः क्रियायाः नास्ति इति वैलक्षण्यं प्रदर्शते। का क्रिया विधातुं शक्यते, का क्रिया न विधातुं शक्यते इति वैलक्षण्यं भेदः इतः परं प्रपञ्चते। पश्यन्तु अयमर्थः सत्यं ज्ञानं मानसिक्रिया सत्यम् इति अर्धाङ्गीकारे ज्ञानस्य मानसक्रियात्वम् अङ्गीकरोति किन्तु विधेयत्वं नाङ्गीकरोति इति स्थितिः। सत्यं ज्ञानं मानसिक्रिया न तु इयं ब्रह्मणि फलं जनयितुम् अर्हति। ज्ञानरूपया क्रियया ब्रह्मणि किमपि फलं न उत्पादयितुं शक्यते। कुतः तस्य स्वयं प्रकाशतया विधिक्रियाकर्म भाव अनुपपत्तेः इति उक्तम्। इदं बहुवारं प्रागपि उक्तं। ब्रह्म स्वप्रकाशं वर्तते, विधिक्रियया विषयीकर्तुं न शक्यते। विधिक्रियाकर्मत्वं, विधिक्रिया इत्युक्ते विधिधातोः ज्ञानमर्थः, तर्हि ज्ञानरूपाया क्रिया सा विधिक्रिया। तस्याः क्रियायाः कर्म इत्युक्ते ज्ञानस्य विषयः, तादृशकर्म भावः इत्युक्ते कर्मत्वं विषयत्वं। विधिक्रियाकर्मत्वं ब्रह्मणि नोपपद्यते, ज्ञानविषयत्वं ब्रह्मणि नोपपद्यते इति बहुधा उक्तम् अस्ति। कुतः ब्रह्मणः ज्ञानविषयत्वं नास्ति वा इत्युक्ते शुद्धस्य ब्रह्मणः ज्ञानविषयत्वं दृश्यत्वं नास्ति इति भामतीकाराणां सिद्धान्तः अद्वैतसिद्ध्यादिषु स्पष्टः वर्तते। तेषां मते यत् ब्रह्म ज्ञानस्य विषयः तद् वृत्त्युपहितमेव, शुद्धं हि ब्रह्म स्वप्रकाशं न दृश्यम् इति भामतीमतम्। तस्य भामतीमतस्य यदस्माभिः अन्येषु ग्रन्थेषु पठ्यते तस्य मूलं प्रायः इदमिति भाति। तस्य स्वयं प्रकाशतया विधिक्रियाकर्मभाव अनुपपत्तेः इत्युक्तम्। तथा च किं जातं, ज्ञानस्य मानसक्रियात्वम् अङ्गीकृत्यापि ब्रह्मणि इयं क्रिया किमपि कर्तुम् अर्हति वा, न कर्तुम् अर्हति। कुतः ब्रह्मणः एतादृशज्ञानरूपक्रिया विषयत्वं नास्ति, ब्रह्मणः स्वप्रकाशत्वमस्ति इति आशयः। अस्तु, इदं वैलक्षण्यं तिष्ठतु। इदानीं तु का क्रिया विधातुं शक्यते इत्येतद् बोधयितुम् अन्यत् किञ्चित् उच्यते। पश्यन्तु, तदेतस्मिन् वैलक्षण्ये स्थिते एव वैलक्षण्यान्तरमाह। इदमेकं वैलक्षण्यमस्ति, अन्यत् वैलक्षण्यं वैलक्षण्यान्तरम् अपि वदति भाष्यकारः। वैलक्षण्यान्तरमाह क्रिया हि नाम सा इति। पश्यन्तु, मूले मूलस्थां पंक्तिं पठामि, तत्र योजना अन्वयः, पदानाम् अन्वयः कथं कर्तव्यः इति भामतीकाराः प्रदर्शयन्ति। मूले किमस्ति, क्रिया हि नाम सा यत्र वस्तुस्वरूपनिरपेक्षैव चोद्यते पुरुषचित्तव्यापाराधीना च। यथा यस्यै देवतायै हविर्गृहीतं स्यात् तां मनसा ध्यायेत् वषट्करिष्यन् इति, संध्यां मनसा ध्यायेत् इति च एवमादिषु। एवं भाष्ये पंक्तिः वर्तते। अस्याः पंक्तेः अर्थः ज्ञातव्यः चेत् पदयोजना प्रथमतः कथं कर्तव्या इति भामतीकाराः निर्दिशन्ति। पश्यामः, उदाहरणं किमस्ति इत्युक्ते यस्यै देवतायै हविर्गृहीतं स्यात् तां देवतां मनसा ध्यायेत् वषट्करिष्यन् इति कश्चित् नियमः अस्ति। तत्र देवताध्यानं विधीयते इति स्थितिः। इदानीं पश्यन्तु, पंक्तिं पठित्वा अर्थं वदामि। यथा देवता संप्रदानक हविर्ग्रहणे देवता वस्तुस्वरूप अनपेक्षा देवता ध्यान क्रिया तां देवतां ध्यायेत् इति अस्ति। यस्यै देवतायै हविः प्रदीयते तस्याः देवतायाः ध्यानं कर्तव्यम् इति पंक्तेः आशयः। किन्तु देवता ध्यानं यदा मया क्रियते तदानीं देवतायाः स्वरूपं यथा कथञ्चित् भवतु, मया कयाचित् रीत्या ध्यानं कर्तुं शक्यते।
देवतायाः स्वरूपं कीदृशम् अस्ति इति ज्ञात्वैव ध्यानं कर्तव्यम् इति स्थितिः नास्ति। तदेव वदन्ति देवता संप्रदानक हविर्ग्रहणे। देवता संप्रदानक हविर्ग्रहणम् इत्युक्ते देवतायै हविः प्रदीयते इति एतावानेव आशयः। देवता संप्रदानक हविर्ग्रहणे देवता वस्तु स्वरूप अनपेक्षा देवता इति यः पदार्थो वर्तते तस्य पदार्थस्य स्वरूपम् अविचिन्त्य एव किञ्चित् ध्यानं देवता ध्यानक्रिया निर्वर्तयितुं मया शक्यते। इदमेकम् उदाहरणम्। अन्यत् योषिति अग्निबुद्धिः कर्तव्या इति प्रायः पञ्चाग्निविद्या प्रकरणे एकम् उपासनं वर्तते। योषिति अग्निबुद्धिः कर्तव्या। तत्र योषित् पदार्थस्य वस्तुतः अग्नित्वम् अस्ति वा नास्ति, किन्तु ध्यानं खलु कर्तव्यम्। ध्यानं तु मया यथा कथञ्चित् कर्तुं शक्यते, तत्र वस्तुस्वरूपं कथमस्ति इति आलोचनस्य अपेक्षा नास्ति। तदेव वदन्ति यथा वा योषिति अग्निवस्त्वनपेक्षा अग्निबुद्धिः या सा क्रिया हि नाम इति योजना। एतादृशी एव क्रिया खलु भवति इत्युक्ते वस्तुस्वरूप निरपेक्षा। वस्तु यथा कथञ्चिदस्तु, किन्तु अहं कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्नोमि। वस्तुतः योषिति अग्नित्वं वर्तते वा न वर्तते, किन्तु योषिति अग्निबुद्धिः कर्तव्या इत्युक्ते मया प्रयत्नेन सा ध्यानक्रिया कर्तुं शक्यते। तत्र योषितः अग्नित्वं नास्ति चेत् मास्तु नाम। योषिति अग्निवस्त्वनपेक्षा अग्निबुद्धिः या सा क्रिया हि नाम इति योजना। नहि यस्यै देवतायै हविर्गृहीतं स्यात् तां ध्यायेत् वषट्करिष्यन् इत्यस्माद् विधेः प्राक् देवता ध्यानं प्राप्तं। पश्यन्तु इदं वैलक्षण्यम्। अनेन विधिना एव देवता ध्यानस्य कर्तव्यत्वम् अस्माभिरवगन्तुं शक्यते। यद्ययं विधिः न स्यात् तर्हि देवता ध्यानं कर्तव्यम् इति कथमपि प्रमाणान्तरेण अस्माभिः प्राप्तुं न शक्यते। किन्तु दार्ष्टान्तिके तथा नास्ति। येन वेदः अधीतः वर्तते, यस्य ईषत् व्युत्पत्तिः वर्तते, येन पदपदानां शक्तिः पदपदार्थसम्बन्धः शक्त्याख्यः अवगतः अस्ति, शाब्दबोधन्यायाः येन अधिगताः सन्ति, तस्य वाक्यं श्रुत्वा ज्ञानं जायते एव। तेन किमपि कर्तव्यं नास्ति। पश्यन्तु, पंक्तिं पठामि, अर्थः अत्यन्तं सरलः अस्ति। सर्वापि शाब्दबोधजनिका सामग्री सन्नद्धा चेत् तत्र इच्छायाः अपि अपेक्षा अस्ति वा नास्ति। इच्छया शाब्दबोधः सम्पादनीयो वा नास्ति। सामग्री अस्ति चेत् शाब्दबोधो भवति। एतस्य एकम् उदाहरणम् अत्यन्तं प्रसिद्धम् उदाहरणम् अस्ति। प्रत्यक्षज्ञानजनिका सामग्री सर्वापि सन्निहिता चेत् चक्षुरुद्घाटनमात्रेण तत्र प्रत्यक्षज्ञानं जायते। तत्र द्रष्टुः इच्छा नियामिका वा नैव नियामिका। द्रष्टुः इच्छा सामग्र्यां न अंतर्भवति इति स्थितिः। तद्वत् शाब्दबोधजनक सामग्री सर्वापि वर्तते चेत् शाब्दबोधो भवत्येव। तत्र इच्छायाः का अपेक्षा अस्ति। इच्छा तत्र शाब्दबोधजनक सामग्र्यां न अंतर्भवति। पश्यन्तु, प्राप्तं तु अधीतवेदान्तस्य विदितपद तदर्थ संबंधस्य अधिगत शब्द न्याय तत्वस्य सदैव सौम्येदम् इत्यादेः तत्वमसि इत्यन्तात् संदर्भात् ब्रह्मात्म भाव ज्ञानं शब्द प्रमाण सामर्थ्यादेव एतादृशं वाक्यं श्रुत्वा ब्रह्मात्मता ज्ञातुं शक्यते। केन ज्ञातुं शक्यते? येन वेदः अधीतः वर्तते, येन पद पदार्थ संबंधः गृहीतः वर्तते, शब्द न्यायाः येन ज्ञाताः वर्तन्ते। तादृशः पुरुषः यदा इदं वाक्यं शृणोति तदानीं तस्य अर्थबोधो भवति, ब्रह्मात्म भाव ज्ञानं जायते, ब्रह्मात्मता अवगन्तुं शक्यते। तदर्थम् इच्छा सामग्र्यां प्रवेशनीया इति नास्ति। अत्र यानि पदानि सन्ति तत्र बहुव्रीहि समासः कर्तव्यः अस्ति। अधीत वेदान्तस्य पुरुषस्य इत्युक्ते अधीतो वेदान्तः येन सः, विदित पद तदर्थ संबंधस्य विदितः पद तदर्थ संबंधः येन सः, अधिगतं शब्द न्याय तत्वं येन सः, तादृशेन पुरुषेण
इच्छां विनापि सामग्री सर्वापि सन्निहिता इति कृत्वा ज्ञानं प्राप्तुं शक्यते। तत्र विधेः कापि अपेक्षा नास्ति। तत्र उदाहरणम् अन्यदेकम् उच्यते। इन्द्रियार्थ सन्निकर्ष सामर्थ्यादिव प्रणिहित मनसः स्फीतालोक मध्यवर्ती कुंभानुभवः। स्फीतालोके कश्चित् कुंभः स्थापितः वर्तते, कश्चित् दृष्टा चक्षुरुद्घाटयति, मनः अपि तत्रैव वर्तते, अन्यत्र मनाः सः पुरुषः न वर्तते, तस्य मनः तत्रैव प्रणिहितं वर्तते, इंद्रिय सन्निकर्षादिकं जायते, आलोकश्च वर्तते, सकलापि प्रत्यक्ष ज्ञानोत्पत्ति सामग्री वर्तते, तर्हि तस्य कुंभानुभवः भवत्येव इति स्थितिः। तदर्थम् इच्छायाः अपेक्षा अस्ति वा, विधिना तत्र ज्ञानं कर्तव्यम् अस्ति वा, विधेरपेक्षा अस्ति वा, प्रत्यक्षजनक सामग्र्याम् इच्छायाः अपेक्षा अस्ति वा, नास्ति इति आशयः। इन्द्रियार्थ सन्निकर्ष सामर्थ्यादिव प्रणिहित मनसः पुरुषस्य स्फीतालोक मध्यवर्ती कुंभानुभवः। एवं तदेव उपपादयन्ति। न हि असौ स्वसामग्री बललब्ध जन्मा सन् मनुजेच्छया अन्यथा कर्तुम् अकर्तुं वा शक्यः। अयं यः कुंभानुभवः, अयं यः घटानुभवः, सः कथं जन्म प्राप्नोति, कथं उत्पद्यते इत्युक्ते तदीय सामग्री वर्तते चेत् उत्पद्यते। सामग्री बलात् अस्य जन्म लब्धं भवति। पुरुषेच्छायाः तत्र सामग्र्यां प्रवेशो नास्ति। तर्हि अयम् एतादृशः घटानुभवः स्वसामग्री बललब्धजन्मा यः घटानुभवः, सः मनुजेच्छया, मनुजस्य इच्छया कर्तुं वा अन्यथा कर्तुं वा अकर्तुं वा शक्यते किं? न शक्यते। दृष्टान्तः कः? देवताध्यानवत्। देवताध्यानं कीदृशमित्युक्ते मनुजेच्छया कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्यते, किन्तु अयं घटानुभवस्तथा न। यद्यपि देवताध्यानमपि ज्ञानविशेषः, घटानुभवः अपि ज्ञानविशेषः, किन्तु इदं वैलक्षण्यमस्ति खलु। इदं वैलक्षण्यम् एव भाष्यकारैः विवक्षितमस्ति। न वैलक्षण्यादित्यत्र घटानुभवः देवताध्यानम् इत्यनयोः ज्ञानत्वाविशेषे अपि घटानुभवः कर्तुम् अकर्तुं वा अन्यथा वा कर्तुं न शक्यते। देवताध्यानं तु कर्तुं शक्यते। अतः देवताध्याने मनुजेच्छायाः अपि अपेक्षा अस्ति। अतः तत्र विधिः अपेक्षितः। घटानुभवस्थले घटानुभवो भवतु एतदर्थं विधिः कोऽपि न अपेक्षितः। तदेव वदन्ति न हि असौ स्वसामग्री बललब्धजन्मा, स्वसामग्री बलात् लब्धं जन्म येन अनुभवेन सः अनुभवः स्वसामग्री बललब्धजन्मा सन् मनुजेच्छया अन्यथा कर्तुम् अकर्तुं वा शक्यः न च शक्यः इति अन्वयः। देवताध्यानवत्, देवताध्यानं तु तथा न कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्यते इति स्थितिः। देवताध्यानवत् येन अर्थवान् अत्र विधिः स्यात्, न च उपासना वा अनुभव पर्यन्तता वा अस्य विधेर्गोचरः। इदानीं विधिच्छायावचनानि कानिचित् सन्ति। आत्मावारे द्रष्टव्य श्रोतव्यो मन्तव्यो निदिध्यासितव्यः, अथवा आत्मेत्येवोपासीत इत्यादि वचनानि सन्ति। अत्र उपासना विधीयते अथवा अनुभव पर्यन्तता विधीयते इति वक्तुं शक्यते खलु। उपासना विधीयते, अनुभव पर्यन्तता। इदानीम् अनुभव पर्यन्तता इत्यस्य कोऽर्थः इत्युक्ते विदित पद तदर्थ संगतिः पुरुषः यः, अधीत वेदान्तः यः, येन शब्द न्यायादयः सर्वे अवगताः, तस्य तु वाक्यश्रवणेन अर्थो भवति, अर्थः ज्ञायते, शब्द प्रमाण सामर्थ्यात् अर्थम् अवगन्तुं शक्नोति इति उक्तं किल। किन्तु तत्र उपासना वा अनुभव पर्यन्तता। इदानीं शाब्दबोधः जातः, यस्य शाब्दबोधजनक सामग्री सन्निहिता वर्तते, तस्य शाब्दबोधः तावत् जातः वर्तते, किन्तु अनुभव पर्यन्तता इत्युक्ते आवृत्तिस्तु तेन कर्तुं शक्यते। आवृत्तिः अपेक्षिता। एकवारं शाब्दबोधो जातः, तत्त्वमसि इति वाक्यं श्रुत्वा कश्चित् अर्थः मया अवगतः, तावता अविद्यानिवृत्तिरस्ति वा? अविद्यानिवृत्त्यर्थम् आवृत्तिः अपेक्षिता खलु। यावत्पर्यन्तं साक्षात्कारो नास्ति तावत्पर्यन्तम् आवृत्तिः असकृदुपदेशात् इति अधिकरणे अपि इदमुक्तमस्ति। तदेव पृच्छन्ति, उपासना विधेर्विषयः भवितुम् अर्हति
अनुभवपर्यन्तता शाब्दबोधः जातः वर्तते किन्तु सः पुनः पुनः आवर्तनीयः यावत्पर्यन्तं साक्षात्कारो न भवति तत् विधेः विषयः भवितुम् अर्हति किल इति प्रश्नः। न च उपासना वा अनुभवपर्यन्तता वा विधेर्गोचरः। अयमपि विधेर्विषयः न कुतः तयोः अन्वयव्यतिरेकावधृतसामर्थ्ययोः साक्षात्कारे वा अनाद्यविद्या अपनये वा विधिमन्तरेण प्राप्तत्वेन पुरुषेच्छया अन्यथा कर्तुम् अकर्तुं वा अशक्यत्वात्। इदमपि प्राक् बोधितम् एव पुनः स्मार्यते। तद् किमित्युक्ते उपासनायाः साक्षात्कारजनकत्वं विधिना बोधनीयम् इति नास्ति। लोके सह कार्यकारणभावः अन्वयव्यतिरेकाभ्यां क्लुप्तः वर्तते। तद्विषयक भावना प्रकर्षेण तद्विषयकः साक्षात्कारो भवति इति लोके कार्यकारणभावः सिद्धः वर्तते। एवमेव ज्ञानस्य आवृत्तिः क्रियते चेत् तत्र साक्षात्कारजनकत्वम् अस्ति इत्यपि लोके क्लुप्तः नियमः। तदर्थं विधेरपेक्षा नास्ति। विधिः कुत्र अपेक्षितः इत्युक्ते प्रत्यक्षेण अनुमित्या वा यत्र कार्यकारणभावः अवगन्तुं न शक्यते तादृशस्थले कार्यकारणभावबोधनार्थं विधेरपेक्षा अस्ति। प्रकृते अनुभवपर्यन्तता वा उपासना वा साक्षात्काररूपफलोद्देशेन वा अविद्यानिवृत्तिरूपफलोद्देशेन वा न विधातुं शक्यते। कुतः कार्यकारणभावस्य अन्वयव्यतिरेकाभ्यामेव प्राप्तत्वात् इति वदन्ति। पश्यन्तु, न च उपासना वा अनुभवपर्यन्तता वा अस्य विधेर्गोचरः। कुतः अस्य विधेर्गोचरः इति न च कुतः तयोः अन्वयव्यतिरेक अवधृतसामर्थ्ययोः अन्वयव्यतिरेकाभ्याम् अवधृतं सामर्थ्यं ययोः तौ अन्वयव्यतिरेक अवधृतसामर्थ्यौ तयोः अन्वयव्यतिरेकावधृतसामर्थ्ययोः साक्षात्कारे वा अनाद्यविद्या अपनये वा तत्र अज्ञानं ज्ञानेनैव निवर्तते इति बोधयितुं तत्र विधेरपेक्षा नास्ति। लोके क्लुप्तः कार्यकारणभावः किञ्च भावना प्रकर्षेण साक्षात्कारो जायते इति बोधयितुमपि विधेरपेक्षा नास्ति। तदेव वदन्ति साक्षात्कारे वा तज्जन्य अविद्या अपनये वा विधिमन्तरेण प्राप्तत्वेन। उपासनायाः इत्युक्ते निधिध्यासनस्य आवृत्तेः विधिमन्तरेणापि प्राप्तिरस्ति इति कृत्वा पुरुषेच्छया अन्यथा कर्तुम् अकर्तुं वा अशक्यत्वात्। तस्मात् किं निगमनं? तस्मात् ब्रह्मज्ञानं मानसी क्रिया अपि न विधिगोचरः। ब्रह्मज्ञानं मानसी क्रियास्तु नाम किन्तु सा क्रिया विधातुं न शक्यते। सा क्रिया विधेर्विषयो न भवति। पुरुषचित्तव्यापाराधीनायाः क्रियायाः वस्तुस्वरूप निरपेक्षिता क्वचित् अविरोधिनी यथा देवताध्यानक्रियायाः न ह्यत्र वस्तुस्वरूपेण कश्चित् विरोधः। पश्यन्तु, तत्र उदाहरणद्वयं किमर्थम् उक्तम् इत्यत्र कारणं वदन्ति। उदाहरणद्वयं किम् इति पश्यन्तु। यस्यै देवतायै हविर्गृहीतं तां मनसा ध्यायेत् वषट्करिष्यन्। अत्र देवताध्यानं विधीयते इति स्थितिः। देवताध्यानं मया क्रियते, तत्र वस्तु यथा अस्ति तथापि मया ध्यानं कर्तुं शक्यते, तत्र कोऽपि विरोधो नास्ति इति एका स्थितिः। वज्रहस्तः पुरन्दरः इति इन्द्रस्य वर्णनं मन्त्रेषु उपलभ्यते। यदा इन्द्राय हविः प्रदत्तं प्रदीयमानं वर्तते तदानीम् इन्द्रस्य ध्यानं कर्तव्यं। तर्हि वज्रहस्तः पुरन्दरः इत्यादि मन्त्रैः प्रतिपादितं स्वरूपं मया तत्र ध्यायते चेत् कोऽपि दोषो नास्ति। तत्र किं जातम् इत्युक्ते यथा वस्तु अस्ति तथैव मया ध्यानं कृतम् इति एका स्थितिः। अपरा स्थितिः का इत्युक्ते योषिति अग्निबुद्धिः। अत्र का स्थितिः इत्युक्ते वस्तुतः योषितः अग्नित्वं नास्त्येव किन्तु मया ध्यानमात्रं कृतम् इत्युक्ते वस्तु अन्यथा वर्तते, ध्यानम् अन्यथा कृतम्। प्राक्तने उदाहरणे यथा वस्तु वर्तते तथैव तस्य वस्तुनः ध्यानं कृतम् इति उदाहरणद्वयं किमर्थम् अत्र प्रदत्तं वर्तते इति संक्षेपेण ज्ञापयितुम् इच्छन्ति भामतीकाराः इति स्थितिः। पुनः पङ्क्तिं पठित्वा अर्थं वदामि। तस्मात् ब्रह्मज्ञानं मानसी क्रिया अपि न विधिगोचरः। इतः अत्र फुल् स्टाप् स्थापनीयम्। अनन्तरम् उदाहरणद्वयं किमर्थं, किं वैलक्षण्यमस्ति द्वयोः उदाहरणयोः इति बोधयन्ति।
पुरुष चित्त व्यापार अधीनायाः तु क्रियायाः वस्तु स्वरूप निरपेक्षिता क्वचित् अविरोधिनी यथा देवता ध्यान क्रियायाः। पश्यन्तु, देवता ध्यान क्रियाया वर्तते सा पुरुष व्यापार अधीना वर्तते, किंतु वस्तु स्वरूप निरपेक्षा अपि वर्तते, किंतु वस्तु स्वरूप विरोधिनी न। यथा वस्तु वर्तते तथैव वस्तुनः ध्यानं क्रियते इति स्थितिः। न ह्यत्र वस्तु स्वरूपेण कश्चित् विरोधः इत्युक्ते इन्द्रः यथा अस्ति तथैव मया तस्य ध्यानं कृतं, किन्तु इच्छाजन्यमिदं ज्ञानम् इति तु विशेषः। पुरुष चित्त व्यापार अधीनायास्तु क्रियायाः वस्तु स्वरूप निरपेक्षिता क्वचित् अविरोधिनी यथा देवता ध्यान क्रियायाः न ह्यत्र वस्तु स्वरूपेण कश्चित् विरोधः क्वचित् वस्तु स्वरूप विरोधिनी। क्वचित् ध्यान क्रिया यथा वस्तु अस्ति तथा न भवति, ध्यानम् अन्यादृशं वर्तते, वस्तु अन्यादृशं वर्तते। क्वचित् वस्तु स्वरूप विरोधिनी अपि क्रिया अस्ति पुरुष चित्त व्यापार अधीना, क्वचित् वस्तु स्वरूप विरोधिनी यथा योषित् पुरुषयोः अग्निबुद्धिः इत्येतावता भेदेन निदर्शन मिथुन द्वयोपन्यासः। तत्र उदाहरणद्वयं किमर्थम् उक्तम् इत्युक्ते क्वचित् उभयत्र साम्यं किमस्ति, पुरुष व्यापार अधीनत्वं क्रियायाः वर्तते, वैलक्षण्यं किमस्ति, कुत्रचित् यथा वस्तु वर्तते तथैव ध्यानं क्रियते, कुत्रचित् वस्तु अन्यथा वर्तते ध्यानं तु अन्यथा क्रियते इति एतावानेव भेदो वर्तते। अतः तत्र निदर्शन मिथुन द्वयस्य उपन्यासः कृतः। क्रिया एव इति एवकारेण वस्तुतन्त्रत्वम् अपाकरोति। इदानीं पश्यन्तु, क्रिया एव इत्यत्र एवकारः वर्तते। कुत्र अस्ति क्रिया एव? आदौ एव अस्ति इति भाति। क्रिया हि नाम सा यत्र वस्तु स्वरूप निरपेक्षा एव चोद्यते, तत्र एवकारः वर्तते। एवकारेण वस्तुतन्त्रत्वम् अपाकरोति इत्युक्ते यथा वस्तु वर्तते तथैव क्रिया अनुष्ठेया इति नास्ति। वस्तु अन्यथा वा भवतु, ध्यानक्रिया तु कर्तुं शक्यते, किन्तु ज्ञानं तथा न, साक्षात्कारः तथा न। वस्तु यथा वर्तते प्रमाणसामग्री अस्ति चेत् तथैव ज्ञातुं शक्यते इति जातम्। एकः विचारः समाप्तः। इतः परं कः विचारः इत्युक्ते तत्र पुनः पुनः उच्यमानमस्ति उपासनं न विधातुं शक्यते, श्रवणमनन निदिध्यासनादिषु विधिर्नास्ति इति पुनः पुनः उच्यते, किन्तु वचनानि सन्ति किल, आत्मेत्येवोपासीत, किमत्र विधि लकारः न वर्तते? वर्तते। तर्हि विधिबोधकानि वचनानि सन्ति, भवता पुनः पुनः तत्र उच्यते विधिर्नास्ति, ज्ञाने विधिर्न सम्भवति, वस्तुतन्त्रज्ञानं पुरुषतन्त्रं न इति बहुवारम् उच्यते। किं तत्र कारणं? विधयः श्रूयन्ते खलु इति प्रश्नः अग्रिमः। ननु आत्मेत्येवोपासीत इत्यादयः विधयः श्रूयन्ते। आत्मेत्येवोपासीत, श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इत्यादयः विधयः श्रूयन्ते। कश्चित् इदं वक्तुं शक्नोति वा, आत्मेत्येवोपासीत इति विधिलकारः श्रूयते खलु, अयं तु प्रामादिकः पाठः। प्रामादिकः पाठः इत्युक्ते वस्तुतः तत्र विधिलकारः न वक्तव्यः आसीत्, किन्तु प्रमादवशात् तथा उच्यते, तत्र विधिलकारो नास्ति एव इति वक्तुं शक्यते वा? न वक्तुं शक्यते। यतो हि वेदवाक्यं किल इदं, यथा साम्प्रदायिकैः अन्यस्य वेदवाक्यस्य यथाविधि रक्षणं बहोः कालात् क्रियमाणमस्ति, तत्रैव वेदराशेः अन्तर्गतस्य सर्वस्यापि रक्षणं यथा क्रियते तथा इदमपि वाक्यं तथैव रक्षितम् अस्ति। अतः इदं प्रमत्तगीतं वेदे तथा नास्ति एव इति वक्तुं न शक्यते। इदमपि अपौरुषेयं वचनं यथा सम्प्रदायं पठ्यमानमस्ति, विधिः नास्ति, इदं केनचित् प्रमादवशात् तथा पठ्यते इति नैव वक्तव्यं। सम्प्रदायः आलोचनीयः वर्तते। पश्यन्तु, ननु आत्मेत्येवोपासीत इत्यादयः विधयः श्रूयन्ते।
न च प्रमत्तगीताः इमानि वचनानि प्रमत्तगीतानि इदं वाक्यं प्रमत्तेन केनचित् उक्तं तथा नास्ति एव वेदे इति न वक्तुं शक्यते न च प्रमत्तगीताः कुतः तुल्यं हि साम्प्रदायिकं भोः अन्यत् वेदवाक्यं यथा सम्प्रदायं रक्षितं स्वरादिकं तथैव रक्षितं तर्हि इदमपि तेनैव क्रमेण यथा सम्प्रदायं रक्षणं कृतमस्ति प्रमत्तगीतम् इति कथं वक्तुं शक्यते न वक्तुं शक्यते तर्हि किं जातं विधिरत्र श्रूयते खलु इति प्रश्नः तदवस्थः एव न च प्रमत्तगीताः तुल्यं हि साम्प्रदायिकं तस्मात् विधेयेन अत्र भवितव्यम् इति पूर्वपक्षी मन्यते अत्र विधिः श्रूयते तर्हि किञ्चित् विधेयम् अत्र अवश्यं स्यात् विधेयेन अत्र भवितव्यम् इत्यत आह तद्विषयालिङ्गादयः इति पश्यन्तु मूले भाष्ये तद्विषये लिङ्गादयः श्रूयमाणाः अपि अनियोज्य विषयत्वात् कुण्ठी भवन्ति इति वाक्यं वर्तते किन्तु भामतीकारैः तद्विषयाः लिङ्गादयः इति पाठः गृहीतः तर्हि भामती मतानुसारेण मूले अपि तथैव पाठः अपेक्षितः इति अवगम्यते अस्माभिः तद्विषयाः लिङ्गादयः इति पश्यन्तु तत्र किम् उत्तरं सत्यं श्रूयन्ते लिङ्गादयः न तु अमी विधिविषयाः भो लिङ्गादयः न श्रूयन्ते इति न वदामि लिङ्गादयः श्रूयन्ते किन्तु विधिबोधकाः न विधिविषयाः इत्युक्ते विधिबोधकाः न कार्यं न ज्ञापयन्ति न तु अमी विधिविषयाः तद्विषयत्वे अप्रामाण्यप्रसङ्गात् पश्यन्तु यदि इमे लिङ्गादयः विधिबोधकाः स्युः कार्यबोधकाः स्युः तर्हि अप्रामाण्यं स्यात् अप्रामाण्यं कथं स्यात् इत्युक्ते अनुवादकत्वेन अप्रामाण्यं स्यात् यत् प्रकारान्तरेणैव प्राप्तुं शक्यते निदिध्यासनं वा अनुभवपर्यन्तता वा प्रमाणान्तरेणैव अन्वयव्यतिरेकादिना प्राप्तुं शक्यते तद्विषयकं कार्यं बोधयित्वा तद् विधाय किं प्रयोजनमस्ति अनुवादकत्वलक्षणम् अप्रामाण्यम् आयाति इति स्थितिः पश्यन्तु तदेव उपपादयन्ति हेयोपादेय विषयो हि विधिः विधिः हेयं वस्तु वा बोधयेत् उपादेयं वस्तु वा बोधयेत् कस्यचित् वस्तुनः हानं कर्तव्यम् इति वा बोधयेत् कस्यचित् वस्तुनः उपादानं कर्तव्यम् इति वा बोधयेत् स एव च हेयः उपादेयो वा यं पुरुषः कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्नोति कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्नोति पुरुषः यं स एव हेयो वा भवति उपादेयो वा भवति तत्रैव च समर्थः कर्ता अधिकृतः नियोज्यः भवति हो यत्र कर्तुम् अकर्तुम् अन्यथा वा कर्तुं सामर्थ्यं वर्तते तादृशं सामर्थ्यं यस्मिन् पुरुषे वर्तते सः पुरुषः समर्थः इति उच्यते सः समर्थः पुरुषः अधिकारी इति वा उच्यते नियोज्यः इति वा उच्यते मीमांसकपरिभाषा इयं तत्रैव च समर्थः कर्तुम् अकर्तुम् अन्यथा वा कर्तुं समर्थः कर्ता अधिकृतः नियोज्यो भवति इति स्थितिः न च एवं भूतानि आत्मश्रवण मनन उपासना दर्शनानि श्रवणं वा मननं वा निदिध्यासनं वा दर्शनं वा एवं विधानि न इत्युक्ते कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्यानि न तर्हि पुरुषः तत्र न नियोजयितुं शक्यते पुरुषस्य नियोज्यत्वं न आगच्छति किमर्थम् इत्युक्ते कारणं सम्यक् स्मरन्तु भामतीकाराणां मते श्रवणं वा मननं वा निदिध्यासनं वा दर्शनं वा एतत् सर्वं ज्ञानरूपं तात्पर्यनिश्चयानुकूलः मानसः व्यापारः श्रवणम् इति विवरणमतं भामतीकाररीत्या श्रवणं नाम शाब्दबोधः मननं नाम अनुमितिः इति वर्तते निदिध्यासनं नाम ज्ञानधारा दर्शनम् इत्युक्ते साक्षात्कारः चतुष्टयमपि श्रवणं मननं निदिध्यासनम् अनन्तरम् आत्मदर्शनं चतुष्टयमपि ज्ञानरूपं ज्ञाने विधिः न सम्भवति ज्ञानं कर्तुं न शक्यते सर्वापि सामग्री सन्निहिता चेत् ज्ञानं भवति ज्ञानस्य कृतिसाध्यत्वं नास्ति इदं मनसि निधाय इदं भामतीकारैः उच्यते एवं भूतानि आत्मश्रवण मनन उपासना दर्शनानि विषय तदनुष्ठात्रोः विधिव्यापकयोः अभावात् विधेरभावः इति प्रयुक्ताः अपि लिङ्गादयः प्रवर्तनायाम् असमर्थाः लिङ्गादयः प्रवर्तनायाम् असमर्थाः
प्रवृत्तिं जनयितुं न शक्नुवन्ति। किमर्थम्? अत्र एकं टेक्निकल पारिभाषिकं किञ्चिदस्ति। विषय तदनुष्ठात्रोः विधिव्यापकयोः अभावात्। यत्र विधिः तत्र द्वयम् अपेक्षितं। विधेर्विषयः अपेक्षितः, कश्चित् नियोज्यः अपेक्षितः। विधेर्विषयः कः? हेयो वा उपादेयो वा। यत्र हेयो वा उपादेयो वा विधेर्विषयो नास्ति, यत्र च नियोज्यः कश्चित् नास्ति, तत्र विधिरपि नास्ति। पश्यन्तु, एका व्याप्तिरस्ति। विधिव्यापकौ द्वौ, विषय तदनुष्ठाता, विषयः तस्य विषयस्य अनुष्ठाता च। इदं विधेः व्यापकम् इत्युक्ते विधिः व्याप्यः। यत्र यत्र विधिः तत्र तत्र विधेर्विषयः अनुष्ठाता च। अयमेकः नियमः, इयमेका व्याप्तिः। यदि विधिव्यापकं द्वयं नास्ति तर्हि व्यापकाभावेन व्याप्याभावो भवति। यत्र विधेर्विषयो नास्ति, यत्र अनुष्ठाता च नास्ति, इत्युक्ते नियोज्यो नास्ति, तत्र विधिरपि नास्ति इति उच्यते। पश्यन्तु, प्रकृते श्रवणमननादिषु तथा कर्तुम् अकर्तुं वा अन्यथा वा कर्तुं शक्यते इति स्थितिर्नास्ति। अतः नियोज्यो नास्ति, हेयम् उपादेयं वा नास्ति ज्ञानं। तत्तु प्रमाणमस्ति चेत् ज्ञानं भवति इति एतावानेव विषयः। अतः विषयोऽपि नास्ति, अनुष्ठातापि नास्ति, अतः विधिरेव नास्ति। व्यापकाभावात् व्याप्याभावः इति इदं तु बहुवारं प्रथमतः अध्यासभाष्यस्य आरम्भे अपि एतादृशः एव कश्चित् नियमः आगतः आसीत्। व्यापकाभावेन यत्र व्याप्याभावः अनुमीयते। पश्यन्तु, पुनः पठामि। विषय तदनुष्ठात्रोः विधिव्यापकयोः अभावात् विधेः अभावः इति प्रयुक्ताः अपि लिङ्गादयः प्रवर्तनायाम् असमर्थाः। लिङ्गादयः प्रयुक्ताः, किन्तु प्रवृत्तिं जनयितुं सामर्थ्यं नास्ति। कुतः? तत्र एकम् उदाहरणम्। उपले इव क्षुरतैक्ष्ण्यं कुण्ठम् अप्रमाणी भवन्ति। उपलः इत्युक्ते पाषाणखण्डः। तत्र मया छुरिकया घर्षणं क्रियते चेत् पाषाणखण्डस्य छेदनं स्याद् वा? न। तत्र क्षुरतैक्ष्णं कुण्ठी भवति। तद्यत् तैक्ष्ण्यमस्ति तस्यैव नाशो भविष्यति, उपलस्य तु किमपि न भवति। एवमेव यद्यपि अत्र लिङ्गादयः श्रूयन्ते, तथापि विधिं बोधयितुं ते सर्वेपि असमर्थाः भवन्ति इति स्थितिः। पश्यन्तु, उपले इव क्षुरतैक्ष्ण्यं कुण्ठम् अप्रमाणी भवन्ति। इदानीम् उदाहरणे अप्रमाणी भवति इत्युक्ते असमर्थं भवति इति। दार्ष्टान्तिके विधिः अप्रमाणी भवति इत्युक्ते कार्यं कर्तुं न शक्नोति इत्यभिप्रायः। अनियोज्य विषयत्वात् इति भाष्ये अस्ति। तत्र समासः सम्यक् ज्ञातव्यः। नियोज्यश्च विषयश्च नियोज्य विषयौ। यत्र नियोज्यः कश्चिदस्ति विषयश्च कश्चिदस्ति तत्र विधिः अस्ति इति प्राक् अस्माभिः व्याप्तिः दृष्टा। नियोज्यः इत्युक्ते अधिकारी, अनुष्ठाता। विषयः इत्युक्ते विधेर्विषयः, यागादिः। यत्र नियोज्योऽपि नास्ति विषयोऽपि नास्ति प्रकृतस्थले श्रवणादिषु, तत्र विधिरपि नास्ति इत्याशयः। समर्थो हि कर्ता अधिकारी नियोज्यः। असमर्थः इत्युक्ते कर्तुं शक्नोति यः सः समर्थः। ज्ञानं कोऽपि कर्तुं शक्नोति वा? कृतिसाध्यत्वं ज्ञाने अस्ति वा? नास्त्येव। तदेव समर्थो हि कर्ता अधिकारी नियोज्यः। असामर्थ्ये तु न कर्तृता, ततो न अधिकृतः, अतो न नियोज्यः इत्यर्थः। यदि विधेः अभावात् न विधिवचनानि किमर्थानि तर्हि वचनानि एतानि विधिच्छायानि इति पृच्छति। पश्यन्तु, तत्र लिङ्गादयः श्रूयन्ते किन्तु विधिः नास्ति इति भवता उक्तं। तर्हि किमर्थम् इदं वचनम् आगतम्? अस्य वचनस्य किं वा प्रयोजनं? किमर्थानि तर्हि इमानि विधिच्छायानि वचनानि इति प्रश्नः। न च अस्तु अनर्थकानि इति वक्तुं शक्यते वा? न वक्तुं शक्यते। कुतः? स्वाध्यायस्य समग्रस्य अध्ययनं विहितं खलु। तर्हि अवश्यं केनचित् प्रामाणिकेन अर्थेन भवितव्यं। किञ्चित् तत्र पुरुषार्थलाभः स्यात्। यदि इमानि अनर्थकानि तर्हि किमर्थं विधिना अध्येतव्यत्वेन निर्दिष्टानि इति प्रश्नः। न च अनर्थकानि युक्तानि स्वाध्यायविध्यधीनग्रहणत्वानुपपत्तेः इति भावः। पश्यन्तु, स्वाध्यायो अध्येतव्यः इति वेदेन बोधितम्।
तत्र स्वाध्यायो नाम स्वपरम्परा प्राप्तवेदशाखा, तत्र इदं वचनम् अस्ति, किन्तु इदम् अनर्थकं चेत् किमर्थं वेदेन अर्थज्ञानोद्देशेन अध्ययनं विहितं स्यात्? अवश्यम् अस्यापि कश्चित् अर्थः वक्तव्यः, इमानि अनर्थकानि इति नैव वक्तव्यं खलु इति प्रश्नः। उत्तरं स्वाभाविकेति। पश्यन्तु मूले भाष्ये कथं पङ्क्तिरस्ति, किमर्थानि तर्हि आत्मा वा अरे द्रष्टव्य श्रोतव्यः इत्यादीनि विधिच्छायानि वचनानि इति प्रश्नः। उत्तरं किं? स्वाभाविक प्रवृत्ति विषय विमुखीकरणार्थानि इति ब्रूमः इति। पश्यन्तु अत्यन्तं सरलः विचारः, इतः परं क्लेशः एव नास्ति। अन्यतः प्राप्ताः एव हि श्रवणादयः विधिस्वरूपैः वाक्यैः अनूद्यन्ते। अत्र आदौ पंक्तौ शोधनम् अपेक्षितं, विधिस्वरूपैः इति लिखितं, विधिस्वरूपैः इति शोधनं क्रियताम्। श्रवणादयः प्रमाणान्तरेण एव अवगताः सन्ति, तदर्थम् अस्य विधेरपेक्षा नास्ति, किन्तु अन्येन प्रमाणेन अवगतं श्रवणादिकम् अनेन वाक्येन अनूद्यते। भोः अनूद्यते चेत् अत्यन्तमेव प्रामाण्यमेव न स्यात् किल इत्युक्ते अनुवादस्यापि किञ्चित् प्रयोजनम् अस्ति इति निरूप्यते। अन्यतः प्राप्ताः एव हि श्रवणादयः विधिस्वरूपैः वाक्यैः अनूद्यन्ते। अस्तु, अनुवादस्य किमपि प्रयोजनमस्ति वा? अनुवादः अत्यन्तमेव निष्प्रयोजनो वा इत्युक्ते अनुवादस्य, अनुवादो नाम कः इति आदौ ज्ञातव्यम्। प्रमाणान्तरेण प्राप्तम् एव अर्थं बोधयति यत् वाक्यं तद् वाक्यमपि अनुवादः इत्युच्यते। तादृशवाक्यात् जायमानः बोधः अपि अनुवादः उच्यते। अनुवादस्य प्रामाण्यं नास्ति, कुतः? अनधिगतः विषयः नास्ति इति कृत्वा। अधिगतमेव विषयीकरोति अनुवादः इति स्थितिः। किन्तु अनुवादस्य प्रयोजनं नास्ति वा? प्रामाण्यं मास्तु, प्रयोजनं नास्ति वा? प्रयोजनम् अस्ति। किं प्रयोजनम् इत्युक्ते प्रवृत्त्यतिशयकरत्वं वर्तते, प्रवृत्तिं प्रति उपयुज्यते। पश्यन्तु एकम् उदाहरणं वदामि। यद्यपि कृतिसाध्यत्वम् अनेन वाक्येन न ज्ञापयितुं शक्यते, तथापि इष्टसाधनत्वं तु ज्ञापयितुं शक्यते। अयमेकः मीमांसकानां प्रमेयविशेषः वर्तते, टेक्निकल कन्सेप्ट एकं वर्तते। विधिना किं कर्तव्यमस्ति? कृतिसाध्यत्वं बोधनीयम्, इष्टसाधनत्वं च बोधनीयम्। मुख्यः विधिः कः? कृतिसाध्यम् अंशं बोधयति चेत्, कर्तुम् अकर्तुम् अन्यथा वा कर्तुं शक्यते यत् तद् बोधयति चेत् कृतिसाध्यत्वं तत्र अस्ति, इष्टसाधनत्वं च तत्र अस्ति इति मुख्यविधित्वं तत्र सम्भवति। किन्तु केषुचित् स्थलेषु कृतिसाध्यत्वं न बोध्यते चेदपि विधिना अन्यद्यत् कार्यं कर्तव्यम्, इष्टसाधनत्वज्ञापनं यत् कर्तव्यं तत् क्रियते चेत् अपि प्रवृत्तौ तस्य उपयोगः अस्ति। यथा अर्थवादवाक्यं श्रुत्वा विधेयस्य प्रशंसा अवगम्यते अथवा निषिद्धस्य निन्दा अवगम्यते, तावतापि प्रवृत्तिं प्रति कश्चित् उपयोगः अस्ति खलु। विधेयस्य प्रशंसा कृता चेत् इदं श्रुत्वा इदं ज्ञात्वा तत्र नियोज्यः प्रवर्तते न वा? प्रवृत्तिजनकत्वं तु वर्तते इति स्थितिः। कृतिसाध्यत्वम् अनेन वाक्येन न ज्ञाप्यते चेदपि इष्टसाधनत्वं तु विध्येकदेशः तु अवश्यं विधिना यः बोधनीयः एकदेशः तं तु अंशं बोधयत्येव इदम् अनुवादवाक्यम् इति ज्ञातव्यम्। अन्यतः प्राप्ताः एव हि श्रवणादयः विधिस्वरूपैः वाक्यैः अनूद्यन्ते। न च अनुवादः अपि अप्रयोजनः प्रवृत्तिविशेषकरत्वात्। अनुवादस्य अप्रयोजनत्वम् अस्ति इति न मन्तव्यम्। अनुवादस्यापि प्रयोजनमस्ति। किं प्रयोजनम्? इष्टसाधनत्वं ज्ञापयति, ततश्च प्रवृत्तिः भवति। यथा अर्थवादवाक्यं श्रुत्वा किञ्चित् विधेयस्य प्रशंसा अवगम्यते, अतः प्रवृत्तौ सः वाक्यार्थः अपि यथा उपयुज्यते तथा प्रवृत्तिविशेषकरत्वात्। प्रकृते किम् इत्युक्ते स्वाभाविक प्रवृत्ति विषय विमुखीकरणार्थानि इति ब्रूमः इति भाष्यकारैः उक्तं खलु, तस्य अर्थः उच्यते। समीचीनं प्रमेयम् अत्र निरूपितम् अस्ति। तथा हि तत्तदिष्ट अनिष्ट विषय इप्सा जिहासापहृत हृदयतया बहिर्मुखो न प्रत्यगात्मनि समाधातुम् अर्हति। कः? लोकः इति अध्याहर्तव्यम्। लोकः इत्युक्ते जनः।
सः प्रत्यगात्मनि समाधातुं न अर्हति। प्रत्यगात्मनि मनसः समाधानं कर्तुं न शक्नोति। किमर्थं? सः बहिर्मुखो वर्तते इति कृत्वा। किमर्थं बहिर्मुखः वर्तते इत्युक्ते अस्य मनः अपहृतं वर्तते। केन अपहृतं वर्तते? पश्यन्तु, सम्यक् ज्ञातव्यं। तत्तदिष्ट विषय इप्सया तत्तदनिष्ट विषय जिहासया च यथाक्रममन्वयः। तत्तदिष्ट अनिष्ट विषय इप्सा जिहासापहृत हृदयतया बहिर्मुखः लोकः न प्रत्यगात्मनि समाधातुम् अर्हति इति वस्तुस्थितिः। श्रुत्या अपि इदं बोधितम् अस्ति। पराञ्चि खानि व्यतृणत् स्वयंभूः तस्मात् परां पश्यन्ति न अंतरात्मन् इति श्रुत्या अपि बोधितम् अस्ति। अनेन विधि स्वरूपेण वचनेन किं क्रियते? किमर्थानि तर्हि इमानि वचनानि इति खलु प्रश्नः। तस्य उत्तरम् उच्यते अत्र। पश्यन्तु, आत्मश्रवणादि विधि स्वरूपैस्तु वचनैः मनसः विषयस्रोतः खिलीकृत्य प्रत्यगात्मस्रोतः उद्घाट्यते। इदं क्रियते। अस्य वचनस्य किं प्रयोजनं? विधिः अत्र नास्ति चेदपि किञ्चित् प्रयोजनमस्ति। मनसः विषयस्रोतः खिलीक्रियते। विषयं प्रति मनसः या धारा, यत् स्रोतः तत् खिलीक्रियते। खिलीकरणम् इत्युक्ते लूस् करणम् इति अभिप्रायः। पूर्वम् अत्यन्तं तत्र टैट् आसीत्, इदानीं तत् खिलीकरणं भवति इति आशयः। एतैः वचनैः किं क्रियते? मनसः विषयस्रोतः खिलीक्रियते। पुनश्च किं क्रियते? प्रत्यगात्मस्रोतः उद्घाट्यते। मनः यथा प्रत्यगात्मनि प्रवर्तेत, मनसः प्रत्यगात्मनि धारा यथा स्यात् तथा किञ्चित् क्रियते इति अभिप्रायः। आत्मश्रवणादि विधिस्वरूपैस्तु वचनैः मनसः, तत्र अनघा इति काचित् अन्म्यूट् कृतवती अस्ति। कदाचित् अन्येषां समस्या स्यात्, कृपया तत्र म्यूट् करोतु। आत्मश्रवणादि विधिस्वरूपैस्तु वचनैः मनसः विषयस्रोतः खिलीकृत्य प्रत्यगात्मस्रोतः उद्घाट्यते इति प्रवृत्तिविशेषकरता अनुवादानाम् अस्ति इति सप्रयोजनतया स्वाध्याय विध्यधीन ग्रहणत्वम् उपपद्यते। इदं वचनम् अत्यन्तं निरर्थकमिति न, प्रवृत्ति अतिशय जनकत्वं वर्तते, प्रवृत्ति विशेषकरत्वम् अस्य वचनस्य अपि वर्तते। अतः स्वाध्याय विधिना एतद् गृहीतम् अस्ति इत्यत्र कापि अनुपपत्तिः नास्ति। इदं जातम्। इतः परम् एकः अल्पः विचारः अवशिष्टः वर्तते। यच्च चोदितम् आत्मज्ञानम् अनुष्ठान अनङ्गत्वात् अपुरुषार्थम् इति तेन उक्तमस्ति। किमित्युक्ते हेयः उप इत्युक्ते पूर्वपक्षं स्मरन्ति चेत् अवगन्तुं शक्यते। कः पूर्वपक्षः आसीत्? हेयं वा उपादेयं वा वस्तु किञ्चित् बोध्यते चेत् हातुः उपादातुश्च पुरुषार्थसिद्धिरस्ति। सिद्धं वस्तु बोध्यते चेत् किं प्रयोजनं? क्रिया अनुप्रवेशं विना, क्रियासम्बन्धं विना सिद्धं वस्तु किञ्चित् ज्ञाप्यते चेत् प्रयोजनं नास्ति, पुरुषार्थसिद्धिर्नास्ति इति पूर्वपक्षः कृतः आसीत्। तस्य पूर्वपक्षस्य अधुना समाधानं क्रियते। पश्यन्तु, यच्च चोदितम् आत्मज्ञानम् अनुष्ठान अनङ्गत्वात् अपुरुषार्थमिति तदयुक्तम्। यद् आत्मज्ञानमत्र बोध्यते तत्र तस्य आत्मनः वा आत्मज्ञानस्य वा अनुष्ठाने प्रवेशो नास्ति, क्रियायां प्रवेशो नास्ति, क्रियासम्बन्धो नास्ति। तर्हि कथं पुरुषार्थसिद्धिः स्यात्? अपुरुषार्थं तदात्मज्ञानम् इति यदुक्तं तदयुक्तं। स्वतः अस्य पुरुषार्थत्वे सिद्धे यत् अनुष्ठान अनङ्गत्वं तद्भूषणं न हि दूषणं। भोः, अयम् अस्माकम् अलङ्कारः आत्मज्ञानेन अविद्यानिवृत्त्या, तत्र ब्रह्मसाक्षात्कारेण अविद्यानिवृत्त्या मोक्षप्राप्तिः, तदर्थं काचित् क्रिया नापेक्षिता। इदम् अस्माकं भूषणम्, अस्माकम् अलङ्कारः, अयं तत्र दोषो न अस्माकं मते इति भाष्यकारैरपि उक्तं। भामतीकाराः तद्वदन्ति। पश्यन्तु, भाष्ये कथमस्ति? यदपि अकर्तव्यप्रधानम् आत्मज्ञानं हान उपादानाय वा न भवति तत् तथैव इत्यभ्युपगम्यते।
अलङ्कारो हि अयम् अस्माकं यत् ब्रह्मात्मगतौ सत्यां सर्वकर्तव्यता हानिः कृतकृत्यता चेति इति वर्तते। यद् भवता दूषणत्वेन उच्यते तदस्माकं दूषणं न, किन्तु भूषणम् अस्माकम् अलङ्कारः वर्तते इति। तत्रैव श्रुतिम् उदाहृतवन्तः भाष्यकाराः। तत्र कञ्चित् तत्र अर्थं वदन्ति भामतीकाराः। तथा च श्रुतिः आत्मानं चेद्विजानीयात् अयमस्मीति पूरुषः किमिच्छन् कस्य कामाय शरीरमनुसञ्ज्वरे इति वर्तते। तत्र अनुसञ्ज्वरे इत्यस्य कोऽर्थः शरीरं परितप्यमानम् अनुतप्येत। संसारदशायां किं भवति, शरीरस्य दुःखेन शरीरे यस्य आत्माध्यासो वर्तते सोऽपि दुःखम् अनुभवति, अहं दुःखी इति तस्य प्रत्ययः भवति। किन्तु यदा विवेको जातः शरीरमन्यत् अहं तु शरीरः अहं तु देहः न इति यस्य ज्ञानं वर्तते सः किमर्थम् इतः परं शरीरम् अनुसञ्ज्वरे। शरीरस्य दुःखं तत् शरीरस्य दुःखं, तावता मम शुद्धस्य आत्मनः किमागतं, शरीरं परितप्यमानम् अनु अयम् आत्मा न परितापम् अनुभवेत् इति अभिप्रायः। अनुसञ्ज्वरेत् शरीरं परितप्यमानम् अनुतप्येत। सुगमम् अन्यत् एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति स्मृतिः। अस्याः स्मृतेः अर्थः अत्यन्तं सुगमः वर्तते, अतः न व्याख्यातं। प्रकृतम् उपसंहरति तस्मात् न प्रतिपत्तीति। तर्हि एतावत्पर्यन्तं किम् उपपादितम् इत्युक्ते मोक्षस्य निर्वर्त्यत्वं नास्ति, विकार्यत्वं नास्ति, प्राप्यत्वं नास्ति, संस्कार्यत्वं नास्ति इति सिद्धान्तः एतावता प्रतिपादितः वर्तते। इतः परं कः भागः अवशिष्टः अस्ति इत्युक्ते पूर्वपक्षिणा एकः पूर्वपक्षसङ्ग्राहकः एकः श्लोकः भामतीकारैः रचितः आसीत् खलु, तत्र समाधानं न उक्तमस्ति। इतः परं भाष्यानुसारेण तत्रत्यानां प्रश्नानां समाधानम् उच्यते। तत्र पूर्वपक्षसङ्ग्राहकश्लोकः कः आसीत् इत्युक्ते अज्ञातसङ्गतित्वेन शास्त्रत्वेन अर्थवत्तया मननादिप्रतीत्या च कार्यार्थात् ब्रह्मनिश्चयः इति पूर्वपक्षसङ्ग्राहकश्लोकः। इतः परं सिद्धान्तसङ्ग्राहकश्लोकः भामतीकारैः इत्थं रचितः अस्ति। कार्यबोधे यथा चेष्टा लिङ्गहर्षादयस्तथा सिद्धबोधे अर्थवत्ता एवं शास्त्रत्वं हितशासनात् इति सिद्धान्तसङ्ग्राहकश्लोकः वर्तते। अनिर्वाच्या विद्या द्वितय सचिवस्य प्रभवतो विवर्ता यस्य इते वियदनिलतेजो भवनयः यतश्चाभूद्विश्वं चरमचरमुच्चावचमिदं नमामस्तद्ब्रह्मा परिमितसुखज्ञानममृतम्।